आदित्यस्तोत्रम् नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुस्सहा राजन् जायते सततं नृणाम् पीडानाशाय राजेन्द्र नामानि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः आदित्यः सविता सूर्यः पूषार्कः श्रीग्रगो रवि भगस्पष्टार्यमाहंसो हेलिस्तेजो निधिर्हरि दीननाथो दिनकरः सप्तसप्ति प्रभाकरः विभावसुरवेदकर्ता वेदांगो वेदवाहनः हरिदस्वः कालवक्त्रः कर्मसाक्षी जगत्पतिः पद्मनी बोधको भानुर्भास्कर करुणाकरः द्वादशात्मा विश्वकर्मा लोहितांगस्तमोदनुदः जगन्नाथो रविन्दाक्षः कालात्मा कश्यपात्मजः भूताश्रयो गृहपतिः सर्वलोक नमस्कृतः जपा कुसुम संकाशो भास्वान्दितिनन्दनः ध्यान्ते सिंह सर्वात्मा लोकनेत्रो विकर्तनः मार्ताण्डो मिहिरः शूरस्तपनो लोकतापनः जगत्कर्ता जगत्साक्षी शनैश्चर पिता जयः सहस्ररश्मिस्तरणिर्भगवान् भक्तवत्सलः वस्वानादिदेवश्च देवदेवो दिवाकरः धन्वन्तरिर्व्याधिहर्ता शत्रुकुष्ठविनाशनः चराचरात्मा मैत्रेयो नितो विष्णुर्विकर्तनः लोकशोकापहर्ता च कमलाकर आत्मभू नारायणो महादेवो रुद्रः पुरुषः ईश्वरः जीवात्मा परमात्मा च सूक्ष्मात्मा सर्वतोमुखः इन्द्रो नलो यमश्चैव नैऋतो वरुणो निलः श्रीद ईशानबिन्दुश्च भौमः सौम्यो गुरुः कविः सौरिर्विदुषुधः केतुः कालः कालात्मको विभुः सर्वदेवमयो देवः कृष्णः कामप्रदायकः या एतैर्नामभिन्नत्यो भक्त्या स्तौति दिवाकरम् सर्वपापविनिर्मुक्तः सर्वरोगविवर्जितः पुत्रवान् धनवान् श्रीमान् जायते स न संशयः रविवारे पठित्यस्तु नामान्येतान् भास्वतः पीडा शान्तिर्भवेत्तस्य गृहाणां च विशेषतः सद्यः सुखमवाप्नोति चायुर्दीर्घं च नीरुजम् इति श्री आदित्यस्तोत्रं सम्पूर्णम्।